आत्मीयाः संस्कृत अध्यापकाः संस्कृतानुरागिणः संस्कृतछात्राश्च अद्य भवत्सु सर्वेषु किञ्चन विशेषनिवेदनं करणीयम् इति अहम् अत्र अस्मि इदानीं वस्तुतः संस्कृतस्य कश्चन अत्यन्तम् अनुकूलः कालः आगतः अस्ति इति भाति यतः एतावतां वर्षाणां सर्वेषाम् अस्माकं कार्यकर्तॄणां संस्कृतानुरागिणां च प्रयत्नस्य फलेन अपि देशे विश्वे च वायुमण्डले संस्कृतानुकूल्यम् इदानीम् आगतमस्ति आगच्छत् अस्ति बहुविधानि आनुकूल्यानि यथा वैश्विकस्तरे पश्यामः चेत् योग आयुर्वेदादीनां प्रचारः तत्रापि विशेषतया योगप्रचारः पुनश्च अन्ताराष्ट्रीययोगदिनस्य आचरणाय जून् एकविंशतिदिनाङ्कस्य अन्ताराष्ट्रीययोगदिनकार्यक्रमसम्बन्धे यदा युनेस्को मध्ये प्रस्तावः पारितः भवन्तः जानन्ति त्रिमासाभ्यन्तरे एकशत अष्टसप्तति देशाः हस्ताक्षरं कृत्वा मतदानं विना प्रस्तावं पारितवन्तः अर्थात् तावत्सु देशेषु इदानीं योगस्य अनुसर्तारः सन्ति सहजतया ते सर्वे योगशास्त्रस्य अपि च योगसूत्राणां मूलं संस्कृतम् इति ते जानन्त्येव सहजतया मूलग्रन्थानां पठनाय ते संस्कृतपठनमपि बहुत्र आरब्धवन्तः संस्कृतविषये इदानीम् एवं योग आयुर्वेद वेदान्त भगवद्गीतादीनां कारणतः विश्वे या जागर्तिः जायते तस्या परिणामः पुनश्च संस्कृतसम्भाषण आन्दोलनकारणेन ये लक्षशः जनाः सम्भाषणाभ्यासं कृतवन्तः अथवा संस्कृतकार्यक्रमेषु आगतवन्तः ते सर्वे अपि संस्कृतानुकूलाः जाताः एव इदानीं गतद्वित्रेषु मासेषु संस्कृतभारत्याः द्वारा देशे विभिन्नजनपदेषु जनपदसम्मेलनानि यानि अभवन् तेषु जनपदसम्मेलनेषु प्रतिस्थानं सहस्राधिकाः जनाः भागं गृहीतवन्तः तदापि सर्वेषाम् अनुभवः यत् जनानां संस्कृते महती रुचिः दृश्यते संस्कृतभारत्याः पत्राचारशिक्षणयोजनाया अस्ति एतस्याः पत्राचारशिक्षणयोजनायाः अपि छात्रसङ्ग्रहस्य इदानीं विशेष अभियानं प्रचलति यद्यपि द्वादशभाषाणां माध्यमेन संस्कृतभारत्याः पत्राचारसंस्कृतशिक्षणयोजना प्रचलति अद्यावधि तत्र प्रतिभाषा तत्र सहस्रं द्विसहस्रम् एवं छात्राः भवन्ति स्म परन्तु एतस्मिन् वर्षे विशेष अभियानं यदा स्वीकृतम् इदानीं लक्षाधिकाः जनाः शिक्षार्थिरूपेण संस्कृतपत्राचारशिक्षणयोजनां प्रविष्टवन्तः तदापि अनुभवः जनाः इच्छन्ति संस्कृतं पठितुमिच्छन्ति तथा समाजे संस्कृतपठितॄणां संख्या दिने दिने वर्धमाना अस्ति सम्भाषणशिबिराणि चालयितुं बहुभ्यः स्थानेभ्यः आह्वानानि आगच्छन्ति सन्ति अस्माकं समीपे तावन्तः शिक्षकाः न सन्ति इति मुख्यः विषयः किञ्च पत्राचारशिक्षणयोजनायां स्थाने स्थाने साप्ताहिकवर्गं प्रत्यक्षपाठम् अपि जनाः इच्छन्ति तस्य अर्थः केवलं कश्चन शुल्कं दत्त्वा शिक्षार्थी अभवत् इति न सः वस्तुतः अग्रे पठितुमिच्छति षण्मासानां शिक्षणान्ते परीक्षादातॄणां प्रतिशतम् अपि पूर्वापेक्षया अधिकमस्ति एवञ्च
सर्वकार परिवर्तनं यत् जातम् इदानीं देशे नरेन्द्र मोदी सर्वकारः इति कथ्यते, भाजपा सर्वकारः इति कथ्यते बहुषु राज्येषु इदानीं, एतत् सर्वकार परिवर्तन समये गत एकवर्ष कालावधौ या परिचर्चा जाता जायमाना अस्ति, परिणामतः पुनः सर्वकारस्य नीतीनां कारणेन अपि जर्मन् संस्कृतभाषयोः केन्द्रीयविद्यालये पाठनसम्बन्धे या चर्चा जाता, एवं भिन्नभिन्नकारणैः संस्कृतविषये इदानीं बहुत्र चर्चा प्रचलति. अपि च भवन्तः स्मरेयुः दशवर्षेभ्यः प्राक् यदा एन् डि ए सर्वकारः आसीत् वाजपेयी प्रधानमन्त्रित्वेन, तदा अपि संस्कृतवर्ष आचरणमासीत्, संस्कृतविषये महती चर्चा आसीत्, पत्रकाराः सहजतया भाजपा सर्वकारम् एन् डि ए सर्वकारं संस्कृतानुकूलम् इति ते एव चिन्तयन्ति, अतः ते तथैव लिखन्ति च. अस्माकं दृष्ट्या तद् उत्तममेव. एवम् अयं सर्वकारः इदानीं यः अस्ति केन्द्रे राज्येषु अपि माध्यमजनानामपि मीडिया जनानामपि पत्रकाराणामपि सर्वदा एवं तत्र तत्र कथनम् अस्त्येव संस्कृतम् अग्रे आगच्छति इत्यादि लेखनानि अपि लिखन्ति वार्तापत्रेषु पत्रिकासु लेखनानि अपि संस्कृतविषये इदानीम् अधिकानि एव जातानि. तद् उत्तममेव. तर्हि यथा इदानीम् अनुकूलकालः आगच्छन्नस्ति, अग्रिमदिनेषु इतोपि अधिकम् आगच्छेत्. भवन्तः जानन्ति अहम् इदानीं तत्र मन्त्रालये भारतीयभाषाणां विकासाय परामर्शदातृरूपेण अपि कार्यं कुर्वन्नस्मि. इदानीम् एवं कार्यकरणसमये न केवलं शिक्षामन्त्रालये, अन्यान्यमन्त्रालयेषु अपि अधिकारिणां समीपे अपि गच्छन्नस्मि. सर्वत्र अधिकारिणः अपि अनुकूलाः एव सन्ति. हा, एतत् सत्यं, सर्वकारव्यवस्थायां तत्र कार्यं मन्दं मन्दं प्रचलति, तत्रत्याः एव समस्याः सन्ति, एतत् सर्वं सत्यमस्ति. केचन क्लेशाः अपि सन्ति, यथा संस्कृतानुरागिणां संख्या अधिका भवति, संस्कृतानुरागिणः व्यक्ततया संस्कृतविषये सम्भाषणस्य आरम्भं कुर्वन्ति, विचारविरोधिनः ये सन्ति ते सहजतया यदि भाजपा उपरि आक्रमणं करणीयम् अथवा सङ्घ उपरि वैचारिकम् आक्रमणं करणीयं तदा सहजतया ते प्रथम आघातं संस्कृत उपरि एव कुर्वन्ति. संस्कृत उपरि आघातः कृतः चेत् प्राचीनपरम्परायाः विरुद्धं, भारतीयत्वस्य विरुद्धम् आघातः इति ते जानन्ति. सहजतया एवम् आघातकर्तारः मर्मस्थानेषु आघातं कुर्वन्ति. संस्कृतं किञ्चन मर्मस्थानं भारतीयप्राणानां मर्मस्थानं संस्कृतम् इति ते अपि जानन्ति, अतः ते अपि आघातं कुर्युः. तेन एतादृशेन वैचारिक आघातेन संस्कृतविषये जनेषु जागृतिः भवति इत्यपि सत्यं. भवतु, परविरोधरूपेण परिचर्चा भवतु, तत्र अस्माकं कौशलम् अपेक्षितं. या चर्चा भवति तां वयं संस्कृतानुकूलचर्चारूपेण परिवर्तयेम इति. एवं तर्हि अद्य एतादृशे समये संस्कृतज्ञानां संस्कृतानुरागिणाम् अस्माकं महत् किमपि कर्तव्यमस्ति इति मम भाति. कुत्र कुत्र आनुकूल्यमस्ति? बहुषु स्थानेषु आनुकूल्यमस्ति. शिक्षामन्त्रालये तावत् केन्द्रसर्वकारः संस्कृताय शिक्षामन्त्री स्वयं श्रीमती स्मृति इराणीमहोदया संस्कृताय बहु किमपि कर्तुं सज्जा अस्ति. संस्कृतिमन्त्री यं कमपि मन्त्रिणं स्वीकरोतु, संस्कृतिमन्त्री महेश शर्मा महोदयः सोपि संस्कृताय किमपि कर्तुं सज्जः अस्ति. सैन्स् एण्ड् टेक्नालजि मन्त्री
हर्षवर्धन महोदय सः अपि सज्जः अस्ति ऐ टि इन्फर्मेशन् टेक्नालजि मन्त्री रविप्रसाद महोदय सोपि संस्कृतानुकूलः कस्यापि मन्त्रिणः उल्लेखं करोतु ते सर्वे संस्कृत अनुकूलाः एव सुषमा स्वराज स्वयं विदेशमन्त्रालयमन्त्री सः अपि संस्कृत अनुकूला भवन्तः जानन्ति कोऽपि संस्कृतविरोधी कोऽपि न सर्वः अपि संस्कृत अनुकूलः एव परन्तु इदानीं तैः सर्वैः सह सम्भाषणसमये तत्र किं किं कर्तुं शक्यते इदानीं विदेशमन्त्रालयद्वारा तत्र विदेशेषु संस्कृतकक्षाणां व्यवस्था भवितुमर्हति संस्कृतप्रचारः भवितुमर्हति संस्कृतचेर्स् भवितुमर्हति संस्कृतपुस्तकानां तत्र विक्रयणं वितरणं भवितुमर्हति बहवः अंशास्सन्ति तथैव दूरदर्शने संस्कृतकार्यक्रमाणां प्रचारः भवितुमर्हति आकाशवाण्यां भवितुमर्हति ऐ टि मन्त्रालयद्वारा भारतीयभाषाणां विकासाय टेक्नालजि डेवलप्मेण्ट् इति विषयः भवितुमर्हति राजभाषा विविधमन्त्रालयानां राजभाषाविभागद्वारा संस्कृतशब्दानाम् इतोपि प्राचुर्येण प्रयोगः भवितुमर्हति अथवा तस्य निर्माणं भवितुमर्हति शिक्षामन्त्रालयद्वारा अपि बहवः कार्यक्रमाः एकेपि कार्यक्रमाः अस्माभिः चिन्त्यन्ते ते कार्यक्रमाः भवितुमर्हन्ति एवं सर्वकाराणां द्वारा अपि बहुविधानि एतादृशानि भवितुमर्हन्ति इदानीं पाण्डुलिपिमिशन् अस्ति तस्य पुनरुज्जीवनं कर्तव्यम् इति चर्चा प्रचलति पाण्डुलिपिग्रन्थानां सम्पादनम् अनुवादः भवितुमर्हति तर्हि यदि एवं सर्वकाराः अपि अनुकूलास्सन्ति चेत् तर्हि किमर्थं कार्यं न भवति किमर्थं संस्कृतस्य विषये अग्रे न गच्छति कार्यं कथं भवति एतदपि अस्माभिः चिन्तनीयम् अवगन्तव्यं केवलं सर्वकारः अनुकूलः अस्ति इति तावता कार्यं न भवति एकम् उदाहरणं वदामि इदानीं या केन्द्रीयविश्वविद्यालयाः इति ये सन्ति सेण्ट्रल् युनिवर्सिटीस् इति उपत्रिंशत् सेण्ट्रल् युनिवर्सिटीस् सन्ति तेभ्यः एकं पत्रं गतमासीत् भवतां विश्वविद्यालये संस्कृतविभागाणाम् आरम्भं कर्तुं शक्यते इति इदानीं सेण्ट्रल् युनिवर्सिटीस् मध्ये संस्कृतडिपार्ट्मेण्ट्स् न सन्ति परन्तु संस्कृतविभागस्य आरम्भं कर्तुं शक्यते इति मानवसंसाधनविकासमन्त्रालयेन पत्रं प्रेषितं पत्रप्रेषणानन्तरम् एकं वर्षम् अभवत् परन्तु अद्यपर्यन्तं ततः किमपि विश्वविद्यालयेभ्यः किमपि पुनः तद्विषये पत्रम् अथवा कार्य तद्विषये कार्यं न कृतम् अद्यपर्यन्तं किमर्थं तत्तत् विश्वविद्यालये पुनः गत्वा तस्य अनुवर्तनकर्तारः अपेक्षिताः अथवा तद्विश्वविद्यालयस्य अधिकारिणः संस्कृतानुकूलाः स्युः एतेषां विश्वविद्यालयानाम् अधिकारिणः कुतः आगच्छन्ति एतस्मात् समाजात् आगच्छन्ति एतस्य समाजस्य एव प्रतिनिधिभूताः ते सर्वे यदि समाजे एवं संस्कृतविषये आग्रहः अस्ति अपेक्षा अस्ति डिमाण्ड् अस्ति तर्हि तस्य समाजस्य प्रतिनिधिभूताः एते अधिकारिणः प्रतिस्पन्दनं कुर्वन्ति अन्यथा तूष्णीं तिष्ठन्ति पत्रमागतं तूष्णीं तिष्ठन्ति अथवा समाजे क्रियाशीलाः सक्रियाः सन्ति तर्हि अपि ते गत्वा एवं पत्रमागतं तस्य किञ्चित् क्रियान्वयनं क्रियताम् इत्यादि अथवा किं करणीयम् इति कल्पनां यच्छन्ति तेभ्यः कीदृशविभागः भवितुमर्हति तेन संस्कृतविभागेन तस्मिन् केन्द्रीयविश्वविद्यालये किं संस्कृतकार्यं कर्तुं शक्यते कल्पनां ददाति चेत् ते पुनः किमपि कुर्युः कल्पनादातारः अपि न सन्ति संस्कृतपक्षतः अस्मदीयैः जनैः तत्र गत्वा किमपि तद्विषये वार्ता न कृता अतः तथैव भवति एवमेव एन् डि ए प्रथमसर्वकारसमये दशवर्षेभ्यः प्राक् एकवारं सर्वकेन्द्रीयविद्यालयेभ्यः एकं पत्रं गतमासीत् मानवसंसाधनमन्त्रालयात् किमित्युक्ते एकादशद्वादशकक्षयोः संस्कृतपाठनाय
छात्रसङ्ख्या पर्याप्ता नास्ति चेदपि संस्कृतशिक्षकनियुक्तिं कर्तुं शक्यते इति. दशवर्षाणाम् अनन्तरम् इदानीं तद्विषये किञ्चित् किञ्चित् प्रवर्तते. एतावन्ति वर्षाणि तद्विषये किमपि एतत् न अभवत्. यदा तदा यदा पत्रं गतं, ये प्राचार्याः संस्कृतानुकूलाः संस्कृतप्रेमिणः ते तस्य पत्रस्य उपयोगं कृतवन्तः. अन्ये सर्वे तु तूष्णीं पत्रं सञ्चिकायां स्थापितवन्तः. अतः मम निवेदनं अस्मासु एव यत् अथवा अस्माभिः चिन्तनीयं कथं क्रियान्वयनं भवति इति, अथवा कदा संस्कृतस्य प्रयोगः भवति अथवा संस्कृतकार्याणां संस्कृतानुकूलपदानां स्थापनं भवति इत्युक्ते, यदा समाजे सार्वत्रिकरूपेण डिमाण्ड् इति अभियाचना भवति, तदा संस्कृतम् आवश्यकम् इति समाजः चिन्तयति, तदा तत् समाजप्रतिनिधिभूताः एतादृशप्राचार्याः, केन्द्रीयविद्यालयप्राचार्याः तत्समाजतः आगताः, तदा ते संस्कृतस्य अनुकूलपदानां स्थापनं ते कुर्वन्ति, अन्यथा तूष्णीं तिष्ठन्ति. अतः अस्माकं कार्यं सर्वकारस्य समीपे प्रार्थना इति न. वयं सर्वदा संस्कृतज्ञाः गत 50 वर्षेषु संस्कृतविकासाय सर्वकार अभिमुखं सर्वकारं पृच्छन्तः स्थितवन्तः. अतः किमपि नाभवत्. इदानीम् अस्माभिः दिशपरिवर्तनं करणीयं, समाजाभिमुखं भवितव्यं, समाजे गन्तव्यं, समाजे जागृतिः आनेतव्या, समाजे एवं संस्कृतम् आवश्यकम् इति डिमाण्ड् निर्माणं करणीयं. तर्हि अस्माभिः जनजागरणं करणीयं. तदर्थम् अस्माभिः जनाभिमुखं जनाभिमुखैः भवितव्यं, न तु सर्वकाराभिमुखैः. एतत् कार्यं कथं भवति? एकम् इदानीं पापुलर् डिमाण्ड् अभियाचना एतत् निर्मातव्या चेत् कर्तारः के इति प्रश्नः आयाति. संस्कृताय यद्यपि इदानीम् अन्य सर्वविधसङ्घटनानि संस्थाः संस्कृतानुकूलाः धार्मिकसंस्थाः सन्ति, सांस्कृतिकसंस्थाः, सामाजिकसङ्घटनानि, सेवासङ्घटनानि, सेवासंस्थाः, शैक्षिकसंस्थानानि सन्ति. एते सर्वे अपि संस्कृतानुकूलाः एव, परन्तु तेषां सर्वेषां प्रधानं कार्यं संस्कृतकार्यं न. प्रत्येकं संस्थायाः प्रत्येकं सङ्घटनस्य स्वस्य स्वस्य किञ्चन प्रधानं कार्यं भवति. अतः ते तत् स्वीयं प्रधानं कार्यं कर्तुम् आवर्षम् उद्यताः भवन्ति. हा, कदाचित् एकवारं संस्कृतकार्यार्थमपि ते अस्माभिस्सह सम्मिलिताः भवेयुः. परन्तु संस्कृतहितरक्षणं संस्कृतकार्यकरणं तदेव तेषां प्रधानं कार्यं न. तर्हि संस्कृतस्य हितरक्षणाय, संस्कृतस्य प्रचाराय, शिक्षणाय प्रधानतया कैः कार्यं करणीयम् इति प्रश्नः आयाति. इदानीं यद्यपि संस्कृतानुकूलसर्वकारः, तथापि तदर्थं जन आन्दोलनं यदि न उत्पादयामः, तथापि सर्वकारः स्वयं किमपि न प्रवर्तते. यतः तेषां तु यत्र एवम् अधिक आक्रोशः अस्ति, अधिक डिमाण्ड् अस्ति, अधिकं यः विषयः चर्चायामस्ति, तत्र तेषाम् अवधानं गच्छति. तर्हि सर्वकारस्य अपि अवधानम् आकर्षितुं, देशस्य अवधानम् अत्र संस्कृतं प्रति आकर्षितुं, संस्कृतं चर्चाविषयं कर्तुं यदि अभियानानि करणीयानि, आन्दोलनानि करणीयानि, सङ्घर्षः करणीयः, तर्हि तदर्थम् एका शक्तिः आवश्यकी किल, जनाः अपेक्षिताः किल. कर्तारः के? इदानीम् उदाहरणार्थं तत्र टेट् परीक्षा अस्ति,
शिक्षकवृत्तिं प्राप्तुं या राज्यैः सञ्चाल्यमाना टीचर् एलिजिबिलिटि टेस्ट् अस्ति, तत्र इदानीं केवलम् अष्टसु राज्येषु केवलं तत्र संस्कृतविषये परीक्षा भवति, अन्यराज्येषु न. यदि संस्कृतविषये टेट् परीक्षा न भवति तर्हि कथं शिक्षकनियुक्तिः भवति? तर्हि तदर्थं सङ्घर्षः कैः करणीयः? इदानीं कैः क्रियमाणः नास्ति, तर्हि अतः किमपि न प्रचलति, अग्रे न गतम्. संस्कृतज्ञैः खलु एतदर्थं सङ्घर्षः करणीयः. अष्टराज्यानि विहाय अन्यराज्येषु किमर्थम् एतद्विषये इतोपि सङ्घर्षः न अभवत्? संस्कृतशिक्षकाः, संस्कृतानुरागिणः वयं जीवन्तः एव स्मः. अस्माकं जीवितकाले यदि तस्य निमित्तं यदि वयं सङ्घर्षं न कुर्मः तर्हि कैः करणीयम्? अन्ये केऽपि आगत्य न कुर्वन्ति, संस्कृतज्ञैः एव करणीयं भवति. कर्णाटके इदानीं एकादशद्वादशकक्षयोः पाठनार्थं 2000 शिक्षकाणां नियुक्त्यर्थं विज्ञापनाः प्रकाशिताः पत्रिकासु, परन्तु तत्र संस्कृतविषयस्य शिक्षकाणाम् उल्लेखः एव नास्ति. उत्तरप्रदेशे माडेल् स्कूल्स् इति यानि केन्द्रीय अनुदानेन पोषितयोजना आरब्धा, 1500 वा 1000 वा किमपि माडेल् विद्यालयाः आरब्धाः, तत्र संस्कृतविषये एव न स्थापितः. CBSE अथवा केन्द्र अनुदानं प्रचलति, परन्तु संस्कृतविषयः, संस्कृतशिक्षकाः न नियुक्ताः एव तत्र. एवम् एकैकं स्वीकरोति चेत् बहवः विषयास्सन्ति यदर्थं न्यायोचित स्थानं प्राप्तुं संस्कृतार्थम् इदानीम् आन्दोलनं करणीयं, सङ्घर्षः करणीयः. कैः करणीयम् एतत्? यदि आन्दोलनं न करोति, सङ्घर्षं न करोति, तर्हि न सिद्ध्यति, कार्यं न भवति. संस्कृतज्ञाः, संस्कृतशिक्षकाः, संस्कृतछात्राः वयं यदि एतत् कार्यं कुर्मः संस्कृतस्य रक्षा भवेत्. अन्यथा एवमेव कालः गच्छेत्, यथा यथा वयं संस्कृतशिक्षकाः, संस्कृतछात्राः रोदनं कुर्वन्तः, परदूषणं कुर्वन्तः, अन्येषाम् उपरि दोषान् आरोपयन्तः जीवनं यापयेम, अग्रिमकाले जनाः इतिहासं पठेयुः यत् अमुकसमये ये संस्कृतशिक्षकाः, संस्कृतज्ञाः, संस्कृतविद्वांसः आसन्, ते परदूषणं कुर्वन्तः, आत्मकर्तव्यं न कृतवन्तः, अतः संस्कृतस्य हानिः अभवत् इति. अतः गम्भीरतया अस्माभिः इदानीं चिन्तनीयमस्ति, सङ्घर्षं विना, आन्दोलनं विना संस्कृतस्य कृते कोऽपि किमपि न ददाति. संस्कृत अनुरागी चेदपि तस्य अन्य आद्यताः सन्ति इति कारणतः तस्य अवधानम् अन्यत्र भवति. अनुकूलकालः अस्ति इति तु सत्यम्, अनुकूलसमयः आगतः इति अपि सत्यं, परन्तु सहजतया, सरलतया संस्कृतकार्यं न भवति. तदर्थम् अस्माभिः उच्चध्वनिना डिमाण्ड् करणीयं भवति, अभियाचना करणीया भवति, अस्माकं संस्कृतध्वनिः सर्वत्र श्रुतः भवेत्. तत्कार्यं कर्तुं संस्कृतशिक्षकैः, संस्कृत अध्यापकैः, संस्कृतविद्वद्भिः, संस्कृतज्ञैः, संस्कृतछात्रैश्च अस्माभिः विशेषयोजना करणीया भवति, समयः दातव्यः भवति. तदर्थम् इतस्ततः अटनीयं भवति. पुनः जनजागरणकार्यं करणीयं चेत्, विचारप्रचारः करणीयः चेत्, संस्कृतस्य आवश्यकता जनमानसे स्थापनीया चेत् तदर्थं समयः दातव्यः भवति. अहं विद्वान् अस्मि चेत् केवलं न पर्याप्तम्, इदानीं क्रियावान् अपि भवेयं. मया तदर्थम् अटनीयं भवति, जनसङ्घटनं करणीयं भवति, कार्यक्रमाणाम् आयोजनं करणीयं भवति, तदर्थं धनव्ययः करणीयः भवति, समयः दातव्यः भवति. पठनपाठने केवलमहं तत्परः अस्मि चेत् न पर्याप्तम्, इदानीं समयस्य आवश्यकता अस्ति.
सामाजिकसक्रियतायाः कार्येषु अस्माभिः एतादृशेषु कार्यक्रमेषु प्रवृत्तैः भवितव्यमस्ति. एतत् कालस्य आवश्यकता. संस्कृतज्ञैः अस्माभिः अतः इदानीं भिन्नप्रकारेण चिन्तनं करणीयं, भिन्नप्रकारेण जीवनं करणीयं, भिन्नप्रकारेण कार्यं करणीयं, सम्भूय कार्यं करणीयं, समाजे अवतरणीयं, वीथ्याम् अवतरणीयं, लेखनानि लेखनीयानि, भाषणानि करणीयानि, जनसम्पर्कः करणीयः, व्यक्तिं व्यक्तिं सम्मिल्य प्रतिव्यक्तिं गत्वा तत्र अस्माभिः अस्माकं विचारः वक्तव्यः भवति. संस्कृतं सरलं पुनः व्यवहारभाषा भवितुम् अर्हति, अपि च संस्कृतं विकासाय अत्यन्तम् आवश्यकं, भारतस्य विकासाय संस्कृतम् आवश्यकम् इति विचारत्रयं, सरलं साध्यम् अपि च अत्यावश्यकम् इति एतं विचारत्रयं जनमानसे स्थापयितुम् अस्माभिः अद्य क्रियाशीलैः भवितव्यं भवति. तद्विना संस्कृतस्य उन्नतिः न भवति इति अयं विषयः सर्वैः संस्कृतज्ञैः, संस्कृतशिक्षकैः अस्माभिः अवगन्तव्यः. तदर्थं समयः अनुकूलः, परन्तु तस्य अनुकूलसमयस्य उपयोगः अस्माभिः यदि स्वीक्रियेत, क्रियेत, तर्हि किञ्चित् भवेत्. केवलम् अनुकूलसमयः, अनुकूलसर्वकारः इत्येतावता संस्कृतस्य उन्नतिः न भविष्यति, संस्कृतस्य विकासः न भविष्यति. अपि च करणीयम् इति चिन्तयतु कैः. इदानीम् उदाहरणार्थं संस्कृतविज्ञानक्षेत्रे अग्रे शोधकार्याणि करणीयानि, कैः करणीयम्? संस्कृतज्ञैः अस्माभिरेव एतदर्थं योजना करणीया. प्राचीनपाण्डुलिपिग्रन्थानां प्रकाशनं करणीयं, तस्य सम्पादनं कैः करणीयम्? अस्माभिः संस्कृतज्ञैः एव करणीयं भवति. लक्षशः जनाः संस्कृतं पठितुं सज्जाः, तेषां पाठनं के कुर्वन्ति? अस्माभिः संस्कृतज्ञैः एव करणीयं भवति. भाषापाठनस्य नूतनविधपाठ्यपुस्तकानां, पाठ्यप्रक्रमाणां निर्माणं कर्तुं शक्यते, कैः एतत् कार्यं करणीयम्? अस्माभिः संस्कृतज्ञैः एव करणीयम्. आन्लैन् शिक्षणस्य इदानीं बहुविधपाठ्यक्रमान् रचयितुं शक्नुमः, तदर्थं व्यवस्थाः अपि भवितुमर्हति, कैः करणीयम्? अस्माभिः संस्कृतज्ञैः एव करणीयम्. देशे विद्यमानपञ्चलक्षसंस्कृतशिक्षकाणां प्रशिक्षणं करणीयम्. इदानीं तत्र सेवान्तर्गतरूपेण प्रशिक्षणं केवलं सामान्यप्रशिक्षणं सर्वशिक्षकाणां समानतया भवति, परन्तु विशेषप्रशिक्षणम् इति केवलं विज्ञानशिक्षकाणां, गणितशिक्षकाणां भवति. अहम् अधिकारिभिः सह वार्तां कृतवान्, संस्कृतशिक्षकाणामपि प्रशिक्षणव्यवस्था भवितुमर्हति, परन्तु तदर्थं योजना अपि च प्रशिक्षणचिन्तनं, पाठ्यक्रमचिन्तनं, पुनः प्रशिक्षणदानम् एतत् संस्कृतज्ञैः करणीयं भवति, संस्कृतशिक्षकैः एव करणीयं भवति. वयं यदि तद्विषये प्रवर्तामहे तर्हि संस्कृतशिक्षणे गुणात्मकपरिवर्तनम् आनेतुं शक्यते, परन्तु तत् कार्यं प्रत्यक्षतः अस्माभिः संस्कृतज्ञैः एव करणीयम्. एवं बहवः विषयास्सन्ति तत्सम्बद्धं कार्यं संस्कृते नवसाहित्यनिर्माणं कर्तुं शक्यते, सहस्रशः नूतनानां वर्तमानकालिकविषयाणां संस्कृतपुस्तकानि प्रकाशयितुं शक्यन्ते. तत्र अर्थव्यवस्था भवेत्, पठितारः वाचकाः सन्ति वा न वा सः अन्यः विषयः. इदानीं न चेत् पञ्चवर्षानन्तरं, दशवर्षानन्तरं वाचकानां निर्माणं भवेत्. वाचकनिर्माण अनन्तरं साहित्यप्रकाशनं न, साहित्यं प्रथमं, तस्य साहित्यस्य पुनः वाचकानां निर्माणं भवति. तर्हि इदानीं प्रथमं नवसाहित्यनिर्माणं करणीयं, कैः करणीयं? संस्कृतज्ञैः, संस्कृतशिक्षकैः, अस्माभिरेव. अतः प्रथमम् अस्माभिः संस्कृतशिक्षकैः, संस्कृतज्ञैः क्रियाशीलैः भवितव्यम्, अस्माभिः जागृतैः भवितव्यं, समयदातृभिः भवितव्यम्. अनुकूलसमयः इदानीं यः अस्ति, संस्कृतार्थं बहु किमपि कारयितुं शक्यते. बहवः समर्थकास्सन्ति, प्रायोजकास्सन्ति. अपेक्षा संस्कृतशिक्षकाणां, संस्कृतज्ञानं, संस्कृतं ये जानन्ति तेषां समयः, तेषां सक्रियता. अहं चिन्तयामि
एतादृश अवसरः बहुवर्षानन्तरम् आगतः अस्ति. एतादृशसमयः बहूनां दशकाणाम् अनन्तरम् आगतः अस्ति. एतदवगत्य वयं सर्वे संस्कृतज्ञाः, संस्कृतशिक्षकाः, जागृतास्सन्तः, सक्रियाः भवामः इति एतावदेव मम अद्य निवेदनम्.